स्थिरैरङ्गैस्तुष्टवाक्कुं सस्तनूभिद्यसेमहि देवहितं जदायुः सतमिन्नु शरदो अन्तिदेवा जत्रादशत्राजदशन्तनूनां पुत्राशो यत्र पितरो भवन्ति मानो मध्यारीरिघटायुगन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदिति माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः शमीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः ॐ विश्वानि देव सवितत् दुरितानि पराशुभ यद्भद्रं तन्न आशुभ अशतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु अयमारम्भः शुभाय भवतु। अब आग्रह करबन दीपू बाबू से जे बैजनाथ बाबू बैठ जी के अपने माल्यार्पण आ मिथिला श्रृंगार से पाग आ चादर से उनका स्वागत कल जाओ। ताली बजबे में कंजूसी नहीं कल जाओ। अगला